सुरुवात झाली 37 वर्ष झाली 37 सिंचति स वाग्मी भवति चतुर्धा मनश्रं जपति स विद्यावान् भवति सर्वणवाक्यं ब्रह्माद्यावरणौ विद्यात् न विभेति कदाचनेति यो युक्त्वां पुरैर्यजति स श्रवणोपमो भवति यो राजैर्यजति स यशोवान् भवति स मेधावान् भवति यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति यस्साद्य समिद्धिर्यजति स सर्वल्लभते अष्टौ ब्राह्मणान् सम्यक् ग्रामयित्वा सूर्यवर्चस्वी भवति सूर्यग्रहे महानद्यां प्रतिमा सन्निधो वा जप्त्वा सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते